తత్ర బాధకం వినా తద్విరోధేన కల్పనాంతర అనుదయాచ్చ ఫలముఖ గౌరవస్య అదోషత్వాత్ అన్యథా ప్రథమం సర్వైర్గృహీతాపి కార్యాన్వితే శక్తిః సిద్ధార్థదర్శనాత్ గౌరవాచ్చ పరిత్యజ్యేతేతి సాధు సమర్థితం గురుమతం. ప్రథమగృహీతస్య బాధకం వినా పశ్చాత్ పరిత్యాగः ఇది క్రియతే తర్हि భవన్మతే వృద్ధవ్యవహారవశాత్ సర్వేషామపి శబ్దానాం కార్యాన్వితే శక్తిः ప్రథమం జ్ఞాతా భవతి. పరంతు పశ్చాత్ సిద్ధార్థేపి ఇహ నద్యాం పంచవృక్షాः सन्ति इति सिद्धार्थविषयेपि शब्दव्युत्पत्तेः दर्शनात् तत्र कार्यान्विते शक्तिः सिद्धेपि शक्तिः इति कल्पने गौरवात् प्रथमगृहीता कार्यान्विते शक्तिः परित्यज्यतां. सर्वत्र सिद्धार्थे एव शक्तिर्भवतु इति आपद्येत. तथा सति भवन्मतस्य लोपः भवेत्. कार्यान्विते शक्तिः इति सिद्धान्तस्य लोपः भवेत्. अतः प्रथमं यद्गृहीतं प्रमाणबलात् तस्य असतिबाधके पश्चात् तत्परित्यज्य अन्यादृशं कल्पनं न युज्यते इति सिद्धं. तथा च विसंवादिप्रवृत्तौ संवादिप्रवृत्तौ सर्वत्र विशिष्टज्ञानं कारणमिति अङ्गीकरणीयं. ननु पुनः प्राभाकरः शङ्कते ननु स्वविषये ज्ञानं प्रवर्तकम् इति सत्यं. ज्ञानं तावत् यद्विषयकं ज्ञानं भवति तत्रैव विषये प्रवृत्तिर्जायते इति अङ्गीकुर्मः. इदानीं पूर्ववर्तिविषयकं ज्ञानं भवति. इदं त्वेन रूपेण पूर्ववर्तिविषयकं ज्ञानं भवति. तत्ज्ञानं पूर्ववर्तिविषये प्रवृत्तिं जनयति इति अङ्गीकुर्मः. विसंवादिप्रवृत्तावपि पूर्ववर्तिविषयकं ज्ञानम् अस्त्येव. इदम् इत्याकारकज्ञानम् अस्ति. तद्विषये एव प्रवृत्तिः जायते. तादृश ज्ञानविषये शुक्तावेव प्रवृत्तिः जायते. सा च प्रवृत्तिः विसंवादिनी भवति इति अयं विशेषः. किन्तु विसंवादिप्रवृत्तौ इदं ज्ञानमेव प्रवर्तकं जनकमित्यर्थः. विसंवादिप्रवृत्तावपि इदम् इत्याकारकज्ञानमेव जनकं. न तु इष्टज्ञानमपि. नाम इष्टतावच्छेदकप्रकारकज्ञानमपि न जनकम्. इदम् इत्याकारकज्ञानमेव विसंवादिप्रवृत्तावपि कारणं. न तु इदं रजतमित्याकारकम् इष्टतावच्छेदक रजतत्वप्रकारक इदमर्थविशेषज्ञानमपि न कारणं. तद्धि ज्ञायमान इष्टभेदाग्रहे कारणतावच्छेदकं लाघवा. अस्य अयम् अभिप्रायः. इष्टं रजतम्. इष्टं यत् रजतं तद्विषयकज्ञानं प्रवृत्तिं प्रति न कारणं. प्रवृत्तिं प्रति इदं ज्ञानमेव कारणम् इति. कुतः रजतविषयकं ज्ञानं कुतो न कारणमिति चेत् तत् कारणता अवच्छेदकं भवति. रजतविषयक स्मरणात्मकज्ञानविशिष्टं पूर्ववर्तिविषयकम् इदमित्याकारकं ज्ञानं प्रवृत्तिं प्रति कारणम्. एवञ्च कारणता अवच्छेदकम् इष्टरजतविषयकज्ञानम्. इष्टरजतविषयकस्मरणात्मकज्ञानविशिष्टम् इदमित्याकारकज्ञानं कारणं प्रवृत्तिं प्रति इत्युक्ते तत्र कारणे विशेषणस्य रजतज्ञानस्य स्मरणरूपस्य कारणता अवच्छेदकत्वमेव भवति इति इष्टज्ञानस्य कारणत्वं न भवति इति शङ्का. यथा वा कुतः कारणतावच्छेदकस्य कुतः कारणत्वं न भवति इत्युक्ते अन्यथा सिद्धत्वात्. घटं प्रति दण्डः कारणं, दण्डत्वं तु न कारणं. कुतः कारणता अवच्छेदकत्वात्. कारणे दण्डे विद्यमानः दण्डत्वरूपो धर्मः कारणता अवच्छेदको भवति. कारणतावच्छेदकस्य दण्डत्वस्य अन्यथा सिद्धत्वात् यथा वा कारणत्वं न भवति
तद्वत् इष्टज्ञानविशिष्टस्य इदं ज्ञानस्य प्रवृत्तिं प्रति हेतुत्वेन इष्टज्ञानस्य कारणतावच्छेदकत्वात् प्रवृत्तिं प्रति अन्यथासिद्धत्वात् कारणत्वं न सम्भवति इति आशंका इदानीं। तद्धि ज्ञायमान इष्टभेदाग्रहे कारणतावच्छेदकं लाघवात्। अत्र इष्टज्ञानविशिष्टः भेदाग्रहः इदं ज्ञानम् इति एतत् तृतीयं कारणं भवति। इदम् इत्याकारकं ज्ञानं रजतविषयकस्मरणम् इदमर्थे रजतभेदाग्रहः इति त्रीणि कारणानि वर्तन्ते किल। तत्र कार्यकारणभावः एवं कल्प्यते। रजतविषयकज्ञानविशिष्टः भेदाग्रहः इदं ज्ञानञ्च प्रवृत्तिं प्रति कारणम् इति अङ्गीकुर्मः। तथा च रजतविषयकज्ञानस्य भेदाग्रहनिष्ठकारणतायाम् अवच्छेदकत्वात् तस्य अन्यथासिद्धतया कारणत्वं न भवति, दण्डत्ववत् इति शङ्का। अन्यथासिद्धम् एवं हि तत्प्रतिबद्धव्यवहारानुकूलत्वं तद्विषयत्वं रजतज्ञानस्य शुक्तो नास्ति। एवं हि अत्र वदति असिद्धम्। एवं हि तत्प्रतिबद्धव्यवहारानुकूलत्वं तद्विषयत्वं रजतज्ञानस्य तद्विषयत्वं नाम शुक्तिविशेष्यकत्वं। रजतज्ञानस्य शुक्तिविशेष्यकत्वं किल भवद्भिः उच्यते नैयायिकैः। तत्र वदति रजतविषयकज्ञानस्य शुक्तिविशेष्यकत्वसाधकं किमिति चेत् रजतत्वप्रकारकज्ञानजन्यप्रवृत्तिपादानत्वं। रजतत्वप्रकारकज्ञानजन्यप्रवृत्त्युपादानत्वं यत् शुक्तिविशेष्यकत्वं तत् रजतज्ञानस्य नास्ति। कुतः? शुक्तिविशेष्यकत्वं विनापि इदं ज्ञानस्य रजतविषयकज्ञानविशिष्टभेदाग्रहस्य च प्रवृत्तिं प्रति कारणत्वस्वीकारात्। तथा च रजतज्ञानस्य शुक्तिविशेष्यकत्वं न सिद्ध्यति। कथम् अन्यथा ख्यातिः सिद्ध्येते? यदि रजतज्ञानं शुक्तिविशेष्यकं भवेत् तदानीमेव रजतत्वाभाववत् शुक्तिविशेष्यकरजतत्वप्रकारकज्ञानत्वरूपम् अन्यथा ख्यातित्वं सिद्ध्येते। अन्यथा रजतज्ञानस्य शुक्तिविषयकत्वापत्तेः अन्यथा नाम विशेष्यतासाधकं विनापि यदि विशेष्यत्वं स्वीक्रियते तर्हि रजतम् इत्याकारकं यद् ज्ञानमस्ति तत्र विशेष्यं किमपि न भासते। रजतम् इत्याकारकं यद् ज्ञानमस्ति सत्यरजतविषयकं ज्ञानमस्ति तस्यापि शुक्तिविशेष्यकत्वं भवेत्। विशेष्यत्वसाधकप्रमाणाभावेपि विशेष्यत्वम् अङ्गीक्रियते चेत् शुक्तिविशेष्यकत्वापत्तेः भवतु। एतावता किमागतं विसंवादिप्रवृत्तिं प्रति रजतज्ञानं कारणतावच्छेदकं न तु कारणम् इति। तर्हि संवादिप्रवृत्तौ तु इष्टज्ञानं प्रवर्तकम्। इष्टज्ञानं नाम पूर्ववर्तिविशेष्यक इष्टप्रकारकज्ञानं संवादिप्रवृत्तिं प्रति कारणं। तच्च कारणं विशिष्टज्ञानमिति अङ्गीक्रियते। तस्य विशिष्टज्ञानत्वात् अभेदेन अवच्छेदकत्वाभावात् तत्रापि पूर्ववर्तिज्ञानं इष्टविशेष्यक पूर्ववर्तिविशेष्यक इष्टप्रकारकज्ञानं कारणमिति अङ्गीकृतं किल। तत्रापि ज्ञानं कारणतावच्छेदकमेव भवतु। कारणमिति कुतः इति चेत् स्वस्यैव स्वावच्छेदकत्वं न भवति। अतः
अभेदेन अवच्छेदकत्वाभावात् तस्य कारणत्वमेव न तु कारणतावच्छेदकत्वं। विसंवादिप्रवृत्तौ तु भेदाग्रहः अधिकः वर्तते। अतः रटितज्ञानविशिष्टभेदाग्रहस्य कारणत्वात् रटितज्ञानं कारणता अवच्छेदकं भवति। कारणतावच्छेदकत्वात् तत्र रटितज्ञानस्य न कारणत्वम् इति मम सिद्धान्तसारः इति चेत् इति प्राभाकरः उच्यते। नैयायिकः वदति स्वतन्त्रान्वयव्यतिरेकात् इष्टज्ञानं हेतुरेव न तु इतरहेतुतावच्छेदकम् अन्यथा सिद्धं वा। अत्र इष्टज्ञानं नाम रटितज्ञानं। यथा वा भेदाग्रहः हेतुः प्रवृत्तिं प्रति तथा रटितज्ञानमपि प्रवृत्तिं प्रति हेतुः। कुत्र इत्युक्ते विसंवादिप्रवृत्तिं प्रति। प्राभाकरैरपि विसंवादिप्रवृत्तिं प्रति भेदाग्रहः हेतुत्वेन स्वीकृतः। कुतः? अन्वयव्यतिरेकवशात्। भेदाग्रहसत्त्वे प्रवृत्तिः तदभावे प्रवृत्त्यभावः इति अन्वयव्यतिरेकवशात् यथा वा भेदाग्रहस्य भवता विसंवादिप्रवृत्तिः प्रति हेतुत्वं स्वीक्रियते, तद्वत् रटितज्ञानमपि अन्वयव्यतिरेकवशात् हेतुः इति अङ्गीकरणीयं। रटितज्ञानसत्त्वे प्रवृत्तिः तदभावे प्रवृत्त्यभावः इति स्वातन्त्र्येण अन्वयव्यतिरेकयोः विद्यमानत्वात् रटितज्ञानमपि हेतुरेव वक्तव्यं, न तु हेतुतावच्छेदकं, न तु इतरहेतुतावच्छेदकम्। इतरपदेन भेदाग्रहः गृह्यते। भेदाग्रहनिष्ठाया हेतुता तस्याम् अवच्छेदकं न रटितज्ञानं, किन्तु हेतुरेव। यथा भेदाग्रहः स्वतन्त्रान्वयव्यतिरेकात् हेतुः, तथा इष्टज्ञानमपि स्वतन्त्रान्वयव्यतिरेकवशात् हेतुरेव। हेतुत्वादेव अन्यतासिद्धत्वं न भवति। यदि हेतुतावच्छेदकत्वं तदा अन्यतासिद्धिः। न हि इष्टज्ञानमादायैव इष्टभेदाग्रहस्य अन्वयव्यतिरेको येन दण्डत्ववत् तदवच्छेदकम्। घटकारणतावच्छेदकस्य दण्डत्वस्य अन्यतासिद्धत्वात् घटकारणत्वं यथा न भवति, तद्वत् भेदाग्रहनिष्ठ प्रवृत्तिकारणता अवच्छेदकस्य रटितज्ञानस्यापि अन्यतासिद्धत्वात् प्रवृत्तिकारणत्वं न भवति इति पूर्वम् उक्तं। तत्र शङ्कते इदानीं दण्डत्वस्य कारणतावच्छेदकस्य कुतः कारणत्वं न भवति इत्युक्ते तत्र वदति यस्य अन्वयव्यतिरेकौ कारणमादायैव भवतः कारणस्य अन्वयव्यतिरेकौ आदायैव यस्य अन्वयव्यतिरेकौ भवतः तत् अन्यतासिद्धम् इति अन्यतासिद्धस्य लक्षणम्। इदानीं घटस्य कारणं दण्डः। दण्डसत्त्वे घटसत्त्वं, दण्डाभावे घटाभावः इति दण्डस्य अन्वयव्यतिरेकौ आदाय दण्डत्वस्य घटं प्रति अन्वयव्यतिरेकौ स्तः। एवञ्च यस्य अन्वयव्यतिरेकौ स्वातन्त्र्येण न स्तः, किन्तु कारणान्वयव्यतिरेक अनुविधायिनौ अन्वयव्यतिरेकौ स्तः, तदेव कारणतावच्छेदकम् अन्यतासिद्धमिति स्वीक्रियते। दण्डत्वे तु तथा वर्तते। इदानीम् इष्टज्ञानस्य तु प्रवृत्तिं प्रति यौ अन्वयव्यतिरेकौ तौ भेदाग्रहनिष्ठ अन्वयव्यतिरेक अनुयायिनौ न भवतः। भेदाग्रहसत्त्वे प्रवृत्तिसत्त्वं, भेदाग्रहाभावे प्रवृत्त्यभावः इतिवत् रजतज्ञानसत्त्वे प्रवृत्तिः, रजतज्ञानाभावे प्रवृत्त्यभावः इति रजतज्ञानस्य अन्वयव्यतिरेकौ स्वातन्त्र्येण भवतः, न तु भेदाग्रहनिष्ठ अन्वयव्यतिरेक अनुसारिणौ भवतः। एवञ्च कारणमादाय वा यस्या इत्युक्तरीत्या कारणान्वयव्यतिरेकानुविधाय अन्वयव्यतिरेकवत्वमेव अन्यतासिद्धत्वप्रयोजकम्। रजतज्ञानस्य तु तादृश अन्यतासिद्धत्वं नास्ति इति
तस्य कारणतावच्छेदकत्वेपि कारणत्वं भवितुमर्हति इत्यभिप्रायः। तदेव न हि इष्टज्ञानमादायैव इष्टभेदाग्रहस्य अन्वयव्यतिरेकौ येन दण्डत्ववत् तदवच्छेदकम् इति अन्यथा सिद्धं भवेत्। नापि इष्टज्ञानस्य भेदाग्रहगर्भत्वेन अन्वयव्यतिरेकौ येन दण्डरूपवत् तदन्यथा सिद्धं। घटं प्रति दण्डत्वं यथा अन्यथा सिद्धं तथा दण्डरूपमपि अन्यथा सिद्धं। कुतः? कारणगर्भितत्वात्। दण्डरूपे कारणभूतः दण्डः घटको वर्तते। एवञ्च घटकारणदण्डगर्भितत्वात् दण्डरूपं यथा अन्यथा सिद्धं तद्वत् रजतज्ञानं यदि प्रवृत्तिकारणीभूतः भेदाग्रह घटितं स्यात् तर्हि तस्य अन्यथा सिद्धत्वं वक्तुं शक्यते। तदेव इष्टज्ञानस्य रजतज्ञानस्य भेदाग्रहगर्भितत्वं नास्ति कृत्वा भेदाग्रहगर्भितत्वेन अन्वयव्यतिरेको यदि स्यातां तदानीम् अन्यथा सिद्धत्वं भवेत्। तथा नास्ति। येन दण्डरूपवत् तदन्यथा सिद्धम्। अन्यथा स्वतन्त्रान्वयव्यतिरेकसद्भावेपि एवं कारणगर्भितत्वाभावेपि यदि अन्यथा सिद्धत्वम् अङ्गीक्रियते तर्हि अगृहीतभेद इष्टज्ञानं हेतुः अवच्छेदको भेदाग्रहः इत्येव किन्न स्यात्। इदानीं प्रवृत्तिं प्रति रजतज्ञानमपि कारणं भेदाग्रहोऽपि कारणं। तत्र रजतज्ञानविशिष्टभेदाग्रहः कारणं वा भेदाग्रहविशिष्टरजतज्ञानं कारणं वा इत्यत्र विनिगमनाविरहात् रजतज्ञानविशिष्टभेदाग्रहस्य कारणत्वं स्वीकृत्य कारणतावच्छेदकत्वात् रजतज्ञानस्य अन्यथा सिद्धत्वम् उच्यते चेत् भेदाग्रहविशिष्टरजतज्ञानस्य प्रवृत्तिहेतुत्वं स्वीकृत्य कारणतावच्छेदकस्य भेदाग्रहस्य एव अन्यथा सिद्धत्वात् कारणत्वं मास्तु इति प्रश्ने भवता किं समाधानं वक्तुं शक्यते? तदेव अन्यथा अगृहीतभेद इष्टज्ञानं नाम भेदाग्रहविशिष्ट इष्टज्ञानं रजतज्ञानं हेतुः अवच्छेदको भेदाग्रहः इत्येव किन्न स्यात्। यदि तु स्वतन्त्रान्वयव्यतिरेकसद्भावात् अवच्छेदकस्यापि भेदाग्रहस्य कारणत्वं स्वीक्रियते तर्हि तेनैव न्यायेन स्वतन्त्रान्वयव्यतिरेकसत्वात् कारणतावच्छेदकस्यापि रजतज्ञानस्य कारणत्वं भवतु काक्षतिः। अतः उभयोरपि हेतुत्वम् आवश्यकमेव। भेदाग्रहस्यापि प्रवृत्तिकारणत्वम् आवश्यकं, रजतज्ञानस्यापि कारणत्वम् आवश्यकमेव। तस्मात् स्वतन्त्रान्वयव्यतिरेकात् उभयोरपि हेतुत्वं। किञ्च इष्टविषयप्रवृत्तिस्थले प्रवृत्तिमात्रं प्रति इष्टज्ञानस्य हेतुत्वात् इयमपि प्रवृत्तिः तज्जन्या। रजतविषयकप्रवृत्तिस्थले रजतविषयकप्रवृत्तिं प्रति रजतविषयकं ज्ञानं कारणं, पूर्ववृत्तिविशेषकरजतविषयकज्ञानं कारणं। तथैव शुक्तौ या रजतार्थिनः प्रवृत्तिः सापि पूर्ववृत्तिविशेषकरजतत्वप्रकारकज्ञानादेव जायते इति वक्तव्यम्। तद्जन्या क्लृप्तत्वात्, क्लृप्तहेतुं विना कार्यानुत्पत्तेः। तद्विशेष्यक तत्प्रकारकप्रवृत्तिं प्रति तद्विशेष्यक तत्प्रकारकज्ञानं कारणम् इति सतिरजतस्थले दृष्टम्। रजतविशेष्यकरजतत्वप्रकारकप्रवृत्तिं प्रति रजतविशेष्यकरजतत्वप्रकारकज्ञानं यथा कारणं तद्वत् पूर्ववर्तिशुक्तिविशेष्यकरजतत्वप्रकारकप्रवृत्तिं प्रत्यपि शुक्तिविशेष्यकरजतत्वज्ञानं कारणमेव वक्तव्यं। तथा च शुक्तिविशेषकरजतत्वप्रकारकज्ञानस्य भ्रमात्मकस्य विशिष्टज्ञानस्य कारणता स्वीकरणीया भवति इति अन्यथाख्यातिसिद्धिः। क्लृप्तहेतुं विना कार्यानुत्पत्तेः। तत्र इष्टज्ञानजन्यत्वे इष्टविषयप्रवृत्तित्वम् अवच्छेदकं गौरवात्। तथा न इष्टविषयकज्ञानादि यत्र प्रवृत्ति जायते तत्र इष्टविषयकज्ञानं कारणमिति तु
इष्टविषयकप्रवृत्तावेव इष्टविशेष्यकप्रवृत्तावेव विशिष्टज्ञानं कारणम्। इदानीं शुक्तिविशेषिकप्रवृत्तौ इष्टविशेषिकप्रवृत्तित्वरूपकार्यतावच्छेदकं नास्ति इति तत्र इष्टप्रकारकज्ञानस्य कारणत्वं नाङ्गीक्रियते इति शङ्का। इष्टज्ञानजन्यत्वे इष्टविषयकप्रवृत्तित्वम् अवच्छेदकं नाम रजतत्वप्रकारकप्रवृत्तौ रजतत्वप्रकारकज्ञानं कारणम् इति न कल्पनीयं। कुतः? गौरवात् बाधकं विना सामान्ययोः कार्यकारणभावनियमात्। సరే, रटितत्ववद्विशेषिक प्रवृत्तित्वं कार्यतावच्छेदकम् इति न वक्तुं शक्यते इत्यर्थः। भवतु तद्विशेषिक तत्प्रकारकप्रवृत्तौ तद्विशेषिक तत्प्रकारकज्ञानं कारणमित्येव कार्यकारणभावः, न तु तत्प्रकारवद्विशेषिक तत्प्रकारकप्रवृत्तौ प्रकारवद्विशेषिक तत्प्रकारकज्ञानं कारणमिति न कार्यकारणभावः इति। तदेव बाधकं विना सामान्ययोः कार्यकारणभावनियमात्। अतएव तन्नोपाधिरपि इति वर्तते। अतएव नाम गौरवेण रटितत्वद्विशेषिकप्रवृत्तित्वस्य कार्यतानवच्छेदकत्वादेवेत्यर्थः। तन्नोपाधिः रटितत्वप्रकारकप्रवृत्तिहेतुकानुमाने रटितत्ववद्विशेषिकत्वं नोपाधिरित्यर्थः। अयमाशयः शुक्तौ रटितार्थिप्रवृत्तिः रटितत्वप्रकारकज्ञानसाध्या रटितत्वप्रकारकप्रवृत्तित्वात् इति अस्माभिः इदानीम् अन्यथाख्यातिसाधकमनुमानं प्रयुज्यते। शुक्तौ रटितार्थिनः या प्रवृत्तिर्वर्तते सा रटितत्वप्रकारकज्ञानसाध्या शुक्तिविशेषिकरटितत्वप्रकारकज्ञानजन्या। कुतः? रटितत्वप्रकारकप्रवृत्तित्वात् सत्यरटितप्रवृत्तिवत् इति अनुमानेन अस्माभिः अन्यथाख्यातिः साध्यते। अस्मिन् अनुमाने रटितत्वद्विशेषिकत्वम् उपाधिः इति प्राभाकरः वदति। या प्रवृत्तिः रटितत्वद्विशेषिका भवति सैव प्रवृत्तिः रटितत्वप्रकारकज्ञानसाध्या। शुक्तौ या प्रवृत्तिः सा तु रटितत्वाभाववत् शुक्तिविशेषिका भवति, न तु रटितत्वद्विशेषिका। अतः अत्र रटितत्वप्रकारकज्ञानजन्यत्वं नावश्यकं। यत्र यत्र रटितत्वप्रकारकज्ञानसाध्यत्वं तत्र तत्र रटितत्वद्विशेषिकत्वम् इति साध्यव्यापकत्वम् उपाधिर्वर्तते। पक्षे रटितत्वप्रकारकप्रवृत्तित्वं शुक्तौ रटितार्थिप्रवृत्तौ अस्ति, तत्र तु रटितत्ववद्विशेषिकत्वं नास्ति, रटितत्वाभाववत् शुक्तिविशेषिकत्वमेव अस्ति इति पक्षावृत्तित्वात् साधनाव्यापकत्वं च वर्तते इति अयम् उपाधिः इति शङ्का कृता प्राभाकरेण। तत्र वदति अतएव नायम् उपाधिः इति। रटितत्वविशेषिक तत्र तद्विशेषिकप्रवृत्तित्वमेव कार्यतावच्छेदकं, न तु रटितत्ववद्विशेषिकप्रवृत्तित्वं। रटितत्वद्विशेषिकप्रवृत्तित्वस्य कार्यता अनवच्छेदकत्वादेव तत् नोपाधिः, उपाधिरपि न भवति। साध्यव्यापकताग्राहक अनुकूलतर्काभावात् यत्र यत्र रटितत्वप्रकारकज्ञानजन्यत्वं यत्र यत्र प्रवृत्तौ रटितत्वप्रकारकज्ञानजन्यत्वं
तत्र तत्र रजतत्वविशेष्यकत्वमिति साध्यव्यापकत्वग्राहक अनुकूलतर्को नास्ति। रजतत्वविशेष्यकत्वं विनापि रजतत्वप्रकारकप्रवृत्तेः रजतत्वप्रकारकज्ञानजन्यत्वस्य सम्भवात्। अत एव तन्नोपाधिरपि तत् नाम रजतत्वविशेष्यकत्वम् उपाधिर्न भवति। अतः तत्रापि इदं ज्ञानं प्रवर्तकं दैवाधीनं तस्य इष्टविषयत्वमपि इति चेत् तत्रापि नाम विसम्बादिप्रवृत्तावपि शुक्तौ रजतार्थिनः या प्रवृत्तिः जायते तादृशप्रवृत्तावपि इदम् इत्याकारकज्ञानमेव हेतुः। तत्र तादृशज्ञाने इष्टविषयकत्वं तावत् दैवाधीनं भवति। दैवाधीनं नाम सामग्र्यधीनं भवति। क्वचित् रजतत्वप्रकारकत्वं सामग्र्या भवति। ज्ञानं तु इदं ज्ञानमेव प्रवर्तकं भवति। रजतत्वप्रकारकत्वं सामग्र्यवशात् क्वचित् भवति। ननु तत्रापि इदं ज्ञानं प्रवर्तकं दैवाधीनं तस्य इष्टविषयकत्वमपि इति चेत् तत्रापि नाम संवादिप्रवृत्तावपि इत्यर्थः। रजतज्ञानात् या प्रवृत्तिः सा संवादिनी प्रवृत्तिर्भवति। तादृशसंवादिप्रवृत्तावपि इदमित्याकारकं पूर्ववृत्तिविषयकं ज्ञानमेव हेतुः। कदाचित् इदमित्याकारकज्ञाने रजतमपि विषयो भवति, इदं रजतमिति। तत्र रजतविषयकत्व सामग्री यदि भवेत् तदानीं रजतविषयकं कदाचित् भवति। इदं ज्ञानं तु सर्वदा वर्तते एव। अतः इदं ज्ञानमेव प्रवृत्तिं प्रति हेतुः। दैवाधीनं सामग्र्यधीनं तस्य इष्टविषयकत्वं रजतप्रकारकत्वं सामग्र्यधीनमपि इति चेत् तर्हि इष्टे इदमिति ज्ञानादेव प्रवृत्तिः स्यात्। तर्हि किं भवेत्? रजतस्मरणं विनापि इदम् इत्याकारकज्ञानादेव प्रवृत्तिः भवतु। इष्टविषयकस्थले रजतस्मरणभेदाग्रह सहकृत इदं ज्ञानात् प्रवृत्तिः इति भवद्भिरङ्गीकृतं। यदि इदमिति ज्ञानमेव प्रवृत्तिं प्रति हेतुः तर्हि विसम्बादिप्रवृत्तावपि इदमिति ज्ञानमेव कारणम् इति स्वीक्रियताम्। तत्र भेदाग्रहस्य कारणत्वं कुतः? तर्हि न हि अत्रैव नाम विसम्बादिप्रवृत्ताविव तत्रापि नाम सम्बादिप्रवृत्तावपि ज्ञायमान इष्टभेदाग्रहः प्रवर्तकः। एवञ्च सम्बादिप्रवृत्तिः इदमिति ज्ञानादेव सर्वेषामपि प्रवृत्तिः स्यात्। नाम इष्टभेदाग्रहः कारणं तं विना प्रवृत्तिः न भवति इति न शङ्कितुं शक्यते। कुतः? सम्बादिप्रवृत्तौ इष्टभेदाग्रहस्य कारणत्वम् अनङ्गीकारः भवतापि। विसम्बादिप्रवृत्तौ यथा वा इष्टभेदाग्रहः कारणं तथा सम्बादिप्रवृत्तावपि ज्ञायमान इष्टभेदाग्रहः कारणमिति भवता नाङ्गीकृतं। तथा च इष्टं ज्ञानं प्रवर्तकमित्युक्ते इदमिति ज्ञानादपि प्रवृत्तिः भवेत्। एतेन न रजतज्ञानं शुक्तिविषयकं तत्प्रतिबद्धव्यवहार अहेतुत्वादि निरस्तम्। रजतविषयकं ज्ञानं शुक्तिविशेष्यकं न भवति। यदि रजतविषयकं ज्ञानं शुक्तिविशेष्यकं भवेत् तदेव अन्यथा ख्यातिः सिद्ध्यते। इदानीं तद्बाधकम् अनुमानं वदति। रजतप्रकारकज्ञानं शुक्तिविशेष्यकं न भवति। कुतः? शुक्तिपादानकव्यवहार अहेतुत्वात्। शुक्तिपादानकव्यवहारं प्रति यदि हेतुः स्यात् तदानीमेव शुक्तिविषयकं रजतज्ञानं भवेत्। अतः शुक्तिपादानकप्रवृत्त्यहेतुत्वात् रजतज्ञानं शुक्तिविषयकं न भवति इति अनुमानमुक्तं। तदपि अनुमानं निरस्तं। कुतः? पक्षे हेतोभावेन स्वरूपासिद्धत्वात्।
शुक्तिपादानक प्रवृत्ति हेतुत्वमेव अस्ति रटितज्ञानस्य। अतः प्रवृत्ति अहेतुत्वरूप हेतुभावात् स्वरूपासिद्धेः असिद्धेः स्वरूपासिद्धेः। तदुपरि पुनः विशिष्टज्ञानस्य बाधकं शङ्कते। ननु ज्ञानं यथार्थमेवेति व्याप्तिरेव तद्बाधिका, अन्यथाख्यातिबाधिका। तद्बाधिका नाम अन्यथाख्यातिबाधिका। तदभाववति तदभाववद्विशेषिक तत्प्रकारक ज्ञानरूप अन्यथाख्यातौ सर्वं ज्ञानं यथार्थमेव इति व्याप्तिर्बाधिका। ज्ञानं सर्वं यथार्थमेव इति यत्र यत्र ज्ञानत्वं तत्र यथार्थत्वम् इति व्याप्तिरस्ति। इयं व्याप्तिः अन्यथाख्यातो बाधिका इति शङ्का। अत एव उक्तव्याप्तेः अन्यथाख्यातिबाधकत्वादेव अन्यथाख्यातिसाधनं न भवति इति उत्तरत्र अन्वयः। अत एव अन्यथाख्यातिसाधनं न भवति उक्तव्याप्तेः बाधकत्वादेव। अन्यथाख्यातिसाधनं कथं क्रियते तं प्रकारम् अनुवदति। प्रवृत्तिमात्रे विशिष्टज्ञानम् इष्टज्ञानं च हेतुः। प्रवृत्तिसामान्यं प्रति विशिष्टज्ञानं किञ्चिन्निष्ठविशेषितारूपित किञ्चिन्निष्ठप्रकारताशाली ज्ञानं कारणम्। एवम् इष्टविषयकज्ञानं च कारणम्। इष्टतावच्छेदक रटितत्वप्रकारकज्ञानं च कारणं। कुतः लाघवात्। एवं ज्ञानं स्वविषये प्रवर्तकं स्वविषयविशेषिक प्रवृत्तिजनकं सर्वैरेव आद्यप्रवृत्तौ तथा अवगमात् स्वविषये ज्ञानं प्रवर्तकं। कुतः आद्यप्रवृत्तौ तथा अङ्गीकारात्। असत्यस्थले इष्टज्ञानमपि प्रवर्तकं न तु भेदाग्रहे हेतुतावच्छेदकम् इत्येवं रूपेण अन्यथाख्यातिसाधनं न भवति इति चेत् एवञ्च प्रवृत्तिसामान्यं प्रति विशिष्टज्ञानम् इष्टज्ञानं च हेतुर्लाघवात्। ज्ञानं स्वविषये प्रवर्तकं सर्वैरेव आद्यप्रवृत्तौ तथा अवगमात्। असत्यस्थले इष्टज्ञानमपि प्रवर्तकं न तु भेदाग्रहनिष्ठहेतुतावच्छेदकम् इत्येवं पूर्वोक्तयुक्तिभिः यत् अन्यथाख्यातिसाधनं कृतं तत् अत एव निरस्तम्। अत एव नाम ज्ञानं सर्वमपि यथार्थमेव इति व्याप्तिवशात् निरस्तम् इति शङ्का। तत्र समाधानं नैयायिकः वदति तेषाम् अनन्यतासिद्ध अन्वयव्यतिरेकावधारित कारणतामूलकत्वेन तैरेव व्याप्तिबाधात्। भवदुक्ताया व्याप्तिः सैव बाध्यते। तेषां नाम पूर्वोक्तज्ञानानां विशिष्टज्ञानम् इष्टज्ञानं च कारणं ज्ञानं स्वविषये प्रवर्तकम् असत्यस्थले इष्टज्ञानमपि प्रवर्तकम् इत्येवं पूर्वोक्तानां सर्वेषामपि कारणानाम् अनन्यतासिद्ध अन्वयव्यतिरेकवशात् कारणत्वम् अवधारितम्। अनन्यतासिद्ध अन्वयव्यतिरेकवशात् अवधारितं यत् कारणत्वं तन्मूलकत्वेन पूर्वोक्त अन्यथाख्यातिसाधनस्य तैरेव अनन्यतासिद्ध अन्वयव्यतिरेकावधारित कारणताशालिभिः पूर्वोक्तज्ञानैरेव व्याप्तिबाधात्। ज्ञानं सर्वं यथार्थमेव इति व्याप्तेर्बाधात्। तैरेव नाम अन्यथाख्यातिसाधकैः अन्यथाख्यातिसाधकतया यानि उक्तानि तानि सर्वाण्यपि पूर्वोक्तानाम् अनन्यतासिद्ध अन्वयव्यतिरेक अवधारित कारणता मूलकानि।
एवञ्च अनन्यतासिद्धकारणतामूलकैः अन्यथाख्यातिसाधकैः हेतुभिः ज्ञानं सर्वं यथार्थमेवेति भवदुक्ताव्याप्तिः बाध्यते, न तु भवदुक्तव्याप्त्या एतेषां कारणत्वं बाध्यते इत्यर्थः। तैरेव व्याप्तिभावात् कृतहेतुं विना कार्यानुत्पत्तेः विवक्षे बाधकाभावाच्च ज्ञान अयथार्थत्वेपि निष्कम्पप्रवृत्त्याद्युपायस्य वक्ष्यमाणत्वात्। यत्किञ्चित् कार्यं यदि उत्पादनीयं तर्हि तस्य कारणस्य जनकतया कृतानि यानि कारणानि तैरेव कारणैः कार्यम् उत्पत्तुमर्हति। कृतकारणं विना कार्यं तु न उत्पत्तुमर्हति। प्रकृते तु पूर्वोक्तानि सर्वाण्यपि ज्ञानानि प्रवृत्तिं प्रति कारणतया निर्धारितानि। तादृशकारणं विना कार्यं प्रवृत्तिरूपकार्यं नोत्पत्तुमर्हति। एवं विशिष्टज्ञानस्य कारणत्वे बाधकाभावाच्च विपक्षे बाधकाभावाच्च नाम विशिष्टज्ञानस्य कारणत्वे बाधकाभावाच्च एवं ज्ञान अयथार्थत्वेपि निष्कम्पप्रवृत्तिः भवितुमर्हति। यथार्थज्ञानादेव निष्कम्पप्रवृत्तिः इति नास्ति निर्बन्धः। अतः अयथार्थत्वेपि निष्कम्पप्रवृत्त्याद्युपायस्य यथार्थत्वसाधकस्य वक्ष्यमाणत्वात्। अतः अन्यथासिद्धिः अन्यथाख्यातिः अवश्यम् अङ्गीकरणीया भवति। एतेन संस्कारेन्द्रियाभ्यां प्रत्यभिज्ञानवत् शब्दाभासादितो वा परस्परं सम्बन्धविरहिणी एकं ज्ञानं न भवति इति ज्ञानं यथार्थमेवेति व्याप्तिरिति निरस्तम्। एतेन संस्कारेन्द्रियाभ्यां प्रतिविज्ञानवत् शब्दाभासादितो वा परस्परं सम्बन्धविरहिणी एकं ज्ञानं न भवति इति ज्ञानं यथार्थमेवेति व्याप्तिरिति निरस्तम्। अत्र नैयायिकाः किं वदन्ति, अन्यथाख्यातिं स्वीकुर्वन्ति। अन्यथाख्यातिर्नाम पुरोवृत्तिनि अविद्यमानस्य रजतस्य भानम् अन्यथाख्यातिः। अत्र पुरोवृत्तिनि अविद्यमानं यद् रजतं तेन रजतेन साकं पुरोवृत्तिनः सम्बन्धो नास्ति। रजतं तु आपणादौ वर्तते। आपणादौ वर्तमानेन रजतेन साकं पुरोवृत्तिनः सम्बन्धो नास्ति इति तादृशसम्बन्धरहितं रजतं पुरोवृत्तिवस्तु च उभयं वशीकृत्य इदं रजतमित्याकारकम् एकं विशिष्टं ज्ञानं भवति इति यदुच्यते भवद्भिः तत् नैव सङ्गच्छते। परस्परं सम्बन्धविरहिणी विशिष्टमेकं ज्ञानं भवितुं नार्हति। परन्तु प्रतिविज्ञास्थले भवति किल इति चेत् स्वयं देवदत्तः इति प्रतिविज्ञा जायते। तत्र तत्तेदन्तयोः परस्परं सम्बन्धो नास्ति। अथापि तत्तेदन्तावशेक प्रतिविज्ञात्मकज्ञानं जायते। तद्वत् परस्पर सम्बन्धविरहि वस्तुद्वयविषयकम् एकज्ञानं कुतो न भवति इति शङ्का। तत्र तु प्रतिविज्ञायां सामग्री वर्तते। तत्तावशेके संस्कारः अस्ति। पूर्वं तद्देशतत्कालवृत्तित्व अनुभवः आसीत्। तादृश अनुभवजन्यः तत्तावशेकः संस्कारः वर्तते। इदं त्वेन साकम् इन्द्रियसन्निकर्षो अस्ति। एवञ्च
इन्द्रियाभ्यां प्रतिविज्ञाने यथा वा परस्परं सम्बन्धरहितयोरपि ज्ञानं भवति सामग्रीसत्वात्, एवं शब्दाभासात् परस्परसम्बन्धविरहिणोरपि ज्ञानं भवति, शब्दाभासः कारणं। तद्वत् अत्र परस्परसम्बन्धरहितयोः द्वयोः एकज्ञानविषयत्वं कथं भवितुमर्हति? अतः परस्परसम्बन्धविरहि वस्तुद्वयविषयकज्ञानरूपम् अन्यथाख्यातिरूपं ज्ञानं न सम्भवति इति सर्वं ज्ञानं यथार्थमेव इति व्याप्तिः इति तैरुक्तम्। अतः भ्रमस्थलेपि इदमित्याकारकं ज्ञानमन्यत् रजतमित्याकारकं ज्ञानमन्यत् ज्ञानद्वयमपि यथार्थमेव भवति, विशिष्टज्ञानं तु नैव भवितुमर्हति सम्बन्धाभावादिति उक्तं। तत् निरस्तं। कुतः? व्याप्त्याद्यसिद्धेः। पूर्वमेव सर्वं यथार्थमेव इति व्याप्तिः न सिद्ध्यति इति पूर्वमुक्तं। सामग्रीसत्त्वे कार्य आवश्यकत्वाच्च यथा वा प्रतिविज्ञास्थले संस्कारेन्द्रियाभ्यां विशिष्टं ज्ञानं जायते, अत्रापि रजतविषयकः संस्कारः वर्तते। आपणस्थ रजतानुभवजनितः रजतविषयकः संस्कारः वर्तते, पुरोवर्तिना साकम् इन्द्रियसन्निकर्षस्य वर्तते। अतः इन्द्रियसन्निकर्ष रजतविषयकसंस्काराभ्यां रजतपुरोवर्ति उभयविषयकं ज्ञानं भवितुमर्हति, सम्बन्धरहितयोरपि ज्ञानं भवितुमर्हति। अतः विशिष्टज्ञानं भवितुमर्हति इति कृत्वा भ्रमस्थले सर्वं ज्ञानं यथार्थमेव इति व्याप्तिः न सिद्ध्यति। व्याप्त्याद्यसिद्धेः सामग्रीसत्त्वे कार्य आवश्यकत्वाच्च अत्रापि संस्कारः इन्द्रियमिति सामग्री वर्तते इति। पुनरपि विशिष्टज्ञानं विसंवादिप्रवृत्तिस्थले विशिष्टज्ञानं मास्तु इति प्राभाकर एकदेशिनः वदन्ति, तन्मतम् अनुवदति। एकदेशिनस्तु प्राभाकर एकदेशिनस्तु रजतरङ्गयोः रजतरङ्गभेदग्रहात् न युगपत्प्रवृत्तिनिवृत्ति। इदानीं पुरोवर्ति रजतरङ्गयोः रजतरङ्गभेदग्रहात् रजते रजतभेदः गृह्यते, एवं रङ्गे रङ्गभेदस्य गृह्यते। अतः प्रवृत्तिर्निवृत्तिस्य न भवति। कुतः? रजते प्रवृत्तिं प्रति रजतभेदाग्रहः कारणम्। अत्र तु रजतभेदग्रहे एव वर्तते, अतः प्रवृत्तिर्न भवति। एवं रङ्गे निवृत्तिं प्रति रङ्गभेदाग्रहः कारणम्। अत्र तु रङ्गभेदग्रहे एव वर्तते, अतः निवृत्तिर्न भवति इति। कुतः रजते रजतभेदग्रहः नास्ति इति चेत्, यदि रजते रजतभेदग्रहः अस्ति, अतः भेदग्रह अभावरूपकारणाभावात् प्रवृत्तिर्न भवति इति किल उच्यते भवद्भिः। यदि रजते रजतभेदग्रहः अस्ति तर्हि अन्यथाख्यातिरेव भवेत्। रजते वस्तुतः रजतभेदो नास्ति, रजतभेदाभावो भवति रजते रजतभेदग्राहितया रजते रजतभेदग्रहः अन्यथाख्यातिः। एवं रङ्गभेदाभावो भवति रङ्गे रङ्गभेदविषयकत्वात् रङ्गभेदग्रहः अन्यथाख्यातिरेव किल भवेत्। तथा च युगपत्प्रवृत्तिनिवृत्तिवारणार्थं रजतरङ्गयोः रजतरङ्गभेदग्रहः यदि अङ्गीक्रियते तर्हि अन्यथाख्यातिः भवेत् किल। तथा भवदिष्टं कथं सिद्ध्येत् इति अवान्तरशङ्का, न च अन्यथाख्यातिः इति। दोषवशात् पुरोवर्तिनं विहाय स्मृतरजतरङ्गाभ्यां पुरोवर्तिनिभेदग्रहात्। मम अभिप्रायः भवताम् अज्ञातः, अतः स्पष्टीक्रियते। पुरतः रजतं रङ्गञ्च वर्तते, तद्वृत्ति चाकचक्यज्ञानात्
रजतं स्मर्यते। किं रजतं स्मर्यते इत्युक्ते पुरोवृत्तिरजतं विहाय अन्यद् रजतं स्मर्यते। एवं पुरोवृत्तिरङ्गं विहाय अन्यद् रङ्गं स्मर्यते। स्मृतरजतान्तरभेदः पुरोवृत्तिरजते वर्तते। एवं स्मृतरङ्गान्तरभेदस्य पुरोवर्तिरङ्गे वर्तते। अतः तादृशभेदग्रहः अन्यथाख्यातिरूपः न भवति। वस्तुतः तत्र रजतभेदस्य रङ्गभेदस्य सद्भावात्। अतः पुरोवर्तिनोः रजतरङ्गयोः पुरोवर्ति भिन्न रजतरङ्गाभ्यां भेदस्य ग्रहात् भेद अग्रहरूपकारणाभावात् युगपति प्रवृत्तिनिवृत्तिः न भवतः इति अवान्तरशङ्का। न च अन्यथाख्यातिः दोषवशात् पुरोवर्तिनं विहाय पुरोवर्तिनं परित्यज्य स्मृतरजतरङ्गाभ्यां पुरोवर्तिव्यतिरिक्त रजतरङ्गाभ्यां पुरोवर्तिनिभेदग्रहः वर्तते। एवञ्च पुरोवर्तिव्यतिरिक्तं यद् रजतं स्मृतं तद्भेदग्रहः अस्ति। अतः पुरोवर्तिनिभेदग्रहात् अत्र पुरोवर्त्यविषयकस्मृतिविषय रजतरङ्गाभ्याम् इत्यर्थः। पुरोवर्तिनं विहाय स्मृतरजतरङ्गाभ्याम् इत्यस्य पुरोवर्त्यविषयकस्मृतिविषयीभूत रजतरङ्गाभ्यां पुरोवर्तिनिभेदग्रहात् रजतरङ्गप्रतियोगिकभेदस्य पुरोवर्तिनिग्रहात् न युगपत्प्रवृत्तिनिवृत्तिः इत्यन्वयः। एवञ्च किमासीत् अन्यथाख्यातित्वं न भवति। पुरोवर्तिनि रजते पुरोवर्तिव्यतिरिक्तं यत् स्मृतं रजतं तद्भेदः गृह्यते। तद्भेदस्तु वस्तुतः अत्र वर्तते। पुरोवर्तिनि रजते रजतान्तरभेदः वर्तते। रजतान्तरभेदो यदि न स्यात् तर्हि भेदाभावति रजते रजतभेदग्राहीतया अन्यथाख्यातित्वं भवेत्। अतः अन्यथाख्यातिः इति शङ्का भवितुं नार्हति। न च रजतत्वेन स्मृतिः संस्कारगोचर सर्वरजतविषया स्यात् सामान्यप्रत्यासत्ते स्तुल्यत्वादिति वाच्यम्। अत्र शङ्कते पुरोवर्तिरजतम् अयं पश्यति। पुरोवर्तिनि रजते विद्यमानं यत् रजतत्वं तादृशरजतत्वम् अन्यस्मिन्नपि रजते वर्तते इति कृत्वा रजतत्वरूपसमानधर्मेण रजतान्तरस्मृतिः जायते। अत्र पुरोवर्तिरजतनिष्ठ रजतत्वरूपसामान्यधर्मजन्या या स्मृतिः सा स्मृतिः सर्वाण्यपि रजतानि विषयीकुर्यात् रजतत्वस्य सर्वेषु रजतेषु वर्तमानत्वात्। अतः पुरोवृत्तिनं विहाय अन्यदेव रजतं सा स्मृतिः विषयीकरोति इति कथं वक्तुं शक्यते इति शङ्का। न च रजतत्वेन रूपेण या स्मृतिः जायते सा स्मृतिः संस्कारजन्या इति वक्तव्यं। संस्कारस्य रजतत्वविशिष्टसर्वरजतविषयकः भवति। एवञ्च संस्कारगोचर सर्वरजतविषया एव स्मृतिः भवितुमर्हति सामान्यप्रत्यासत्ते स्तुल्यत्वात्। पुरोवर्तिरजतं दृष्ट्वा रजतान्तरस्मरणं रजतत्वरूपसामान्यप्रत्यासत्या एव भवति इति वक्तव्यम्। तादृशसामान्यप्रत्यासक्तिः पुरोवर्तिरजते च वर्तते अन्यत्र विद्यमानरजते च वर्तते इति प्रत्यासत्ते स्थूल्यत्वात् तादृशप्रत्यासक्तिजन्यं स्मरणं पुरोवर्ति तद्भिन्न सर्वरजतविषयकमेव भवेत्। तादृशस्मृतरजते पुरोवर्तिरजतस्यापि अन्तर्भावात् तद्भेदः पुरोवर्तिरजते भवितुमर्हति।
अतः तादृशभेदाभावो भवति रजते रजतभेदावगाह इति अन्यथा ख्यातिरेव इदं ज्ञानम् इति पुनः शङ्का न च रजतत्वेन स्मृतिः संस्कारगोचर सर्वरजतविषया स्यात् सामान्यप्रत्यासत्ते स्तुल्यत्वात् इति वाच्यम् तत्र वदति प्रत्यासत्तेः तुल्यत्वेपि पूर्ववर्तिनं विहाय रजतान्तराणामेव स्मृतिर्भवति दोषवशात् इति यथा वा तत्तांशे रजतत्वे च प्रत्यासत्तावपि इदानीं कश्चित् आपणस्थरजतं पश्यति तदनन्तरं स्मरति रजतं स्मरति स्मरणवेलायां तत्तांशं विहाय रजतं स्मरति तत्र तु सन्निकर्षः वर्तते किल प्रत्यासक्तिः इन्द्रियसन्निकर्षः इन्द्रियसन्निकर्षः तद्देशतत्कालवृत्तित्वांशे रजतत्वांशे च वर्तते इन्द्रियसन्निकर्षस्य तत्तांशे रजतत्वांशे च सत्त्वेपि तादृश इन्द्रियसन्निकर्षजन्य अनुभवजन्य संस्कारवशात् यदा रजतं स्मरति तदानीं तत्तांशं विहाय एव रजतं स्मरति एवञ्च तत्तांशे रजतत्वे च प्रत्यासक्तौ समानायामपि दोषात् यथा वा तत्तांशं परित्यज्य स्मृतिः भवति स्मृतिर्भवति तद्वत् प्रकृते रजतत्वरूपप्रत्यासक्तेः सर्वरजत विषयकत्वेपि दोषवशात् पूर्ववर्तिरजतं विहाय इतररजतस्मृतिः जायते इति वक्तुं दोषात् स्मृत्यनुभव प्रतिबन्धवत् उपपत्तेः इति तदेव यथा वा रजते शुक्त्यादिभ्रमकाले रजतरजतत्वे इति निर्विकल्पकरूपस्य इन्द्रियव्यापारस्य सत्त्वेपि तत्सत्ता नानुभूयते दोषात् तथा अत्रापि दोषात् पुरोवर्तिरङ्गं रजते न स्मर्यते इत्यर्थः इति किञ्च प्रत्यक्षे सामान्यं प्रत्यासक्तिः स्मरणे तु मनः करणं संस्कारः प्रत्यासक्तिः न तु तस्य सामान्यं प्रत्यासक्तिः अकरणत्वात् किञ्च प्रत्यक्षे तावत् सामान्यं प्रत्यासक्तिः सामान्यलक्षणा प्रत्यासक्तिस्तु प्रत्यक्षं प्रति कारणं स्मरणं प्रति तु सामान्यप्रत्यासक्तिः न कारणम् एवञ्च प्रत्यक्षे सामान्यं प्रत्यासक्तिः स्मरणे तु मनः करणं संस्कारः प्रत्यासक्तिः तत्र सामान्यस्य कारणत्वं नास्ति न तस्य सामान्यं प्रत्यासक्तिः अकरणत्वात् तथा च रजतत्वस्य यदि प्रत्यासक्तित्वं स्यात् तदानीमेव तद्बलात् सर्वरजतविषयकस्मृतिः भवितुमर्हति सामान्यस्य प्रत्यासक्तित्वं नास्ति संस्कारे एव प्रत्यासक्तिः एवञ्च संस्कारवशात् केषाञ्चिदेव रजतानां स्मरणं भवति इति वक्तुं शक्यते स्मरणे तु मनःकरणं संस्कारः प्रत्यासक्तिः न तु तस्य सामान्यं प्रत्यासक्तिः अकरणत्वात् तथा च सामान्यस्य प्रत्यासक्तित्वाभावात् रजतत्वेन सर्वरजतविषयकस्मृतिः न भवति केषाञ्चित् रजतानामेव स्मृतिर्भवति स्मृतरजतभेदस्य पुरोवर्तिरजते वर्तमानत्वात् भेदग्रहः अस्ति इति कृत्वा अत्र युगपत्प्रवृत्तिनिवृत्तिः न स्याताम् इति प्राभाकरस्य अभिप्रायः तदेव रजतरङ्गयोः रजतरङ्गभेदग्रहात् न युगपत्प्रवृत्तिनिवृत्तिः अयञ्च भेदग्रहः न अन्यथा ख्यातिरूपः कुतः पुरोवर्तिनिरजते स्मृतरजतान्तर
भेदस्य सत्वात् तद्ग्रहस्य तदभावोपरि तत्प्रकारकत्वरूपम् अन्यथा ख्यातित्वं न सम्भवति। अत्र पूर्ववृत्तिगतरटितत्वात् रटितान्तरं यदा स्मर्यते तदा पूर्ववृत्तिरटितमपि कुतो न स्मर्यते इति चेत् दोषवशात् न स्मर्यते इति स्वीकुर्मः। तथा च युगपत्प्रवृत्तिनिवृत्ति एवं रीत्या वारयितुं शक्येते इति प्राभाकर एकदेशिनः वदन्ति। तन्मतं तन्ना इत्यादिना दूषयेत्। रङ्गरजतयोः इमे रङ्गरजते इति भ्रमस्थले प्राभाकरमते भेदाग्रहात् निर्वाहः न सम्भवति। युगपत् प्रवृत्तिनिवृत्त्योः आपत्तेः इति नैयायिकेन आक्षेपे उद्भाविते तत्र एकदेशिनस्तु इत्यादिना प्राभाकर एकदेशिनां समाधानम् अनूदितं। तत्खण्डनावसरे एकरङ्गरटितमात्रज्ञानानन्तरं तयोरेव यमजयोर्वा विपरीतचतुष्के अतिप्रसङ्गात् अन्यथाख्यातेर्वा इति एकं वाक्यं दृश्यते। तस्य वाक्यस्य अभिप्रायः यथावति इदानीं नावगम्यते। तद्वाक्यस्य विवरणं पश्चात् करिष्यते। इदानीं पुनरपि तत्रैव स्थले प्राभाकराः युगपत् प्रवृत्तिनिवृत्ति वारयितुं प्रकारान्तरम् आरम्भन्ते। तत्प्रकारान्तरमिदानीम् अन्ये तु रजते नेदं रटितमिति ज्ञानं रजतत्व असंसर्ग असंसर्गाग्रहरूपं रजतभेद असंसर्गाग्रहरूपं प्रवृत्तिप्रतिबन्धकमिति। अस्य वाक्यस्य इदं तात्पर्यं रङ्गरजतयोः इमे रजतरङ्गे इति समूहालम्बनभ्रमकाले रजतं यदा अयं रङ्गतया जानाति रङ्गञ्च रजततया जानाति तदानीं रजते इदं रङ्गमिति ज्ञानवत् नेदं रटितमिति ज्ञानमपि भवति। तदेव नेदं रटितमिति ज्ञानं रजतार्थिनः प्रवृत्तेः प्रतिबन्धकं भवति इति उपपादयन्ति। कथमिति चेत् नेदं रटितमिति ज्ञानम् इदं रजतभिन्नम् इत्याकारकं न भवति। कुतः रजते रजतभेदस्य असत्वात् रजतभेदाभाववति रजतभेदावगाहितया अन्यथाख्यातिः भवेत्। अतः अन्यथाख्यातिर्भवेदिति भीत्या नेदं रजतमित्याकारकं ज्ञानं न रजतभेद अवगाहि किन्तु रजतत्व असंसर्ग अग्रहरूपं तज्ज्ञानं। रजतत्व असंसर्गो नाम रजतत्व अभावः। रजतत्वाभावस्य यः असंसर्गः अभावः तदग्रहः। तथा च रजतत्व अभावग्रहाभावरूपम् इति पर्यवसितम्। अथवा रजतभेद असंसर्ग अग्रहरूपं रजतभेदस्य यः असंसर्गः अभावः तद्ग्रहाभावरूपं भवति। एवञ्च नेदं रजतमिति ज्ञानं तावत् रजतत्व अभावग्रहारूपम् इत्युक्त्या रजतत्वग्रहाभावरूपमिति पर्यवसितम्। अतः रजतत्वग्रहाभावस्य विद्यमानत्वात् प्रवृत्तिः तत्र न जायते। तदेव ज्ञानं प्रवृत्तिप्रतिबन्धकम्। एवं रजतभेद असंसर्गः रजतभेदाभावः तदग्रहः इत्युक्त्या रजतत्व अग्रहः इति पर्यवसितम्। एवञ्च रजतत्वाग्रहस्य प्रवृत्तिप्रतिबन्धकत्वात् तत्र रजते प्रवृत्तिः न जायते किन्तु निवृत्तिरेव जायते इति अभिप्रायः। तन्न अन्यवृत्तितया उपस्थितस्य रजतत्वासंसर्गस्य रजतभेदस्य च रङ्गे असंसर्गाग्रहात् निवृत्तिप्रसङ्गात्। तत्र किं वदति अन्यवृत्तितया उपस्थितः यः रजतत्व असंसर्गः
रजतत्व अभावः रजतात् अन्यस्मिन् घटादौ अथवा रंगे वर्तते रजतत्व असंसर्गः। घटादिवृत्तितया ज्ञातस्य रजतत्व असंसर्गस्य एवं घटादिवृत्तितया ज्ञातस्य रजतभेदस्य च रंगे असंसर्ग अग्रहः अस्ति। कथमिति चेत् रंगे तावत् रजतभेद अभावः इदानीं न गृह्यते। रंगं रजततया किल अयं भ्राम्यते, अतः रजतभेद अभावः वर्तते किल, तादृशरजतभेदाभावस्य अग्रहः अस्ति तदानीं। तथा च रजतभेद असंसर्ग अग्रह सत्वात् स एव प्रवृत्तिप्रतिबन्धकः इति प्रवृत्तिभावप्रसङ्गात्। तत्र शङ्का भवेत्, रङ्गे रजतभेदस्य सत्वात् रजतभेद असंसर्गः नास्ति, अतः असंसर्ग अग्रहः कुतो न भवति, असंसर्गग्रहाभावः कथं भवेत् इति चेत् रंगे तावत् रजतत्व असंसर्गस्य वा रजतभेदस्य वा यदि ग्रहः स्यात् तदा अन्यथा ख्यातिर्भवेत्। रंगे रजतत्व असंसर्ग रजतभेदयोः वस्तुतः अभावात् रजतत्व असंसर्ग रजतभेदयोः अभावात् तयोः ग्रहे सति अन्यथा ख्यातिर्भवेत्। अतः रंगे रजतभेदस्य असंसर्गग्रहो नास्ति इति वक्तव्यम्। रजतभेद असंसर्गो नाम रजतभेद अभावः। रजतभेदाभावः रंगे तदानीं न गृह्यते। तथा च रंगे रजतभेद